साङ्ख्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गतकक्षायां वयम् अर्थवद् धातुरप्रत्ययः प्रातिपदिकम् इत्येतस्मिन् सूत्रे मनोरमायां कृत्तद्धित इति सूत्रे तद्धितान्तग्रहणं व्यर्थं स्यात् इति मूलम् आश्रित्य अत्र यत् तद्धितान्तग्रहणं भट्टोजीदीक्षितेन कृतं तेन कृदंशस्य नियामकत्वं नैव अङ्गीक्रियमाणमस्ति इत्ययम् अर्थः गृहीतव्यः कैयटानुसारम्। तेन च कैयटानुयायी अयं ग्रन्थः इति प्रत्येतव्यम्, अथवा कैयटमतम् उपेक्ष्य तत्र भट्टोजीदीक्षितस्य तद्धितग्रहणं कृदंशस्यापि उपलक्षणम् इति मत्वा सिद्धान्तान्तररीत्या ग्रन्थस्य नयनं कर्तव्यम् इति विषये द्वितीय सिद्धान्तानुसारं तद्धितग्रहणं कृदंशस्यापि उपलक्षणं, कृदंशे अपि नियामकत्वं भट्टोजीदीक्षितः अङ्गीकरोति इति मतं यदि अङ्गीकुर्मः तदनुसारं च ग्रन्थं नयामश्चेत् अयं ग्रन्थः भाष्यस्य अतितरां सन्निकटतरः भवति इति विचार्य भावप्रकाशकारोक्तरीत्या वयं मनोरमा ग्रन्थं तद्धितग्रहणं कृदंशस्यापि उपलक्षणमिति रीत्या नयन्तः स्मः। अत्र यदि कृदंशस्य नियामकत्वम् विध्यर्थत्वं यथा कैयटेन अङ्गीकृतं तथैव यदि स्वीक्रियेत तदानीं केचन दोषाः सम्भवन्ति, तेषाम् उद्भावनमपि कर्तव्यमस्ति। तदिदानीं विचार्यते, यदि कृद्ग्रहणं विध्यर्थकमेव स्यात्, नियमार्थकं न स्यात्, तदानीम् एकः न्यायः प्रसरेत्। मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति काचित् परिभाषा वर्तते। मध्ये पठिताः अपवादाः, यद्यपि अपवादानां बाधकत्वमस्ति, तथापि अपवाद्यः यः अंशः तदपेक्षया अपवादानां
व्याप्यत्वं निश्चितमस्ति। तत्र यावता अपवादेन विधिश्चरितार्थः तावन्तम् अंशं प्रबाध्य अवशिष्टे अंशे उत्सर्गस्य प्रवृत्तिः अंगीकर्तव्या भवति। अत्र कदाचित् इयं परिस्थितिः उद्भवति यत्र मध्ये पठितः कश्चित् अपवादः तस्य अग्रे इत्युक्ते पुरस्तात् पश्चात् च उत्सर्गशास्त्रद्वयं भवति। तदानीं पूर्वशास्त्रम् अपवादेन बद्धव्यम् अथवा उत्तरशास्त्रम् अपवादेन बद्धव्यम्, उभयथापि अपोद्यमाने अपवादशास्त्रस्य चारितार्थ्यं वर्तते। तदा कतरत् शास्त्रम् अनेन मध्यस्थितेन अपवादशास्त्रेण बद्धव्यम् इति जिज्ञासायाम् इयं परिभाषा वर्तते। मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्। मध्ये पठिताः अपवादाः पूर्वान् विधीनेव बाधन्ते, उत्तरान् विधीन् न बाधन्ते। तत्र कारणम् इदमस्ति, पूर्वशास्त्रं प्रथमतः बुद्ध्यारूढं, तस्मिन् बुद्धौ आरूढे सति इदम् अपवादशास्त्रम् आरभ्यते। तस्मात् अपवादात् अनन्तरं पुनः शास्त्रान्तरं वर्तते। निश्चितमेव बुद्ध्यारूढः यः पदार्थः तं पदार्थम् अपोद्य इदं मध्यस्थितं शास्त्रं प्रवर्तेत। तथा सति एतस्य अपवादस्य मध्ये पठितस्य पूर्वशास्त्र बाधनेन चारितार्थ्यं जातम्। एतस्यां स्थितौ अपवादशास्त्रीय वाक्यार्थबोधानन्तरं पश्चात् आगतं यत् उत्सर्गशास्त्रं तस्य बाधने अचारितार्थ्यं यद् बीजमासीत् बाधनाय, तद् बीजं हतप्रभं भवति, क्षीणशक्ति भवति इत्यतः उत्तरं शास्त्रं मध्ये पठितः अपवादः बाधितुं नैव शक्नोति। अतः मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति परिभाषा इयं वर्तते। उदाहरणार्थं यथा पश्यामः,
स्त्री प्रत्यय प्रकरणे एकं सूत्रं वर्तते स्वाङ्गाच्चोपसर्जनाद् असंयोगोपधात्। अत्र असंयोगोपधात् इति प्रतिषेधः अस्ति। ततः परं सूत्रमारभ्यते नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च। इदं सूत्रं वर्तते। ङीष् प्रकरणे इमानि सर्वाणि अपि सूत्राणि सन्ति। स्वाङ्गाच्चोपसर्जनाद् असंयोगोपधादिति ङीषं विधत्ते। असंयोगोपधादिति तस्मिन्नेव विधिसूत्रे घटकतया निषेधांशः प्रविष्टो वर्तते। ततः परं पुनः नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इति सूत्रं ङीषं विधत्ते विकल्पेन। इतः परं मध्ये नक्रोडादि बहुवचः इति सूत्रं, ततश्च परं सह नय विद्यमान पूर्वपदाच्च इति सूत्रं वर्तते। अत्र नक्रोडादि बहुवचः इत्यस्मात् नयः अनुवृत्तिर्वर्तते। अतः सहनय विद्यमान पूर्वपदाच्च इति सूत्रं ङीष् निषेधकं सूत्रमस्ति। अत्र ओष्ठ जङ्घा दन्त कर्ण शृङ्ग शब्दाः स्वाङ्ग शब्दाः, तेषाम् उपसर्जनावस्थायां सत्यां पूर्वसूत्रेण ङीष् प्राप्नोति, तस्य निषेधाय असंयोगोपधात् इति निषेधः पठ्यते। मध्ये तस्यैव निषेधस्य प्रतिप्रसवः अपवादरूपः ओष्ठजङ्घादन्तकर्णशृङ्गाच्च इत्येतावान् अंशः नासिकोदरौष्ठ इति सूत्रे पठ्यते। अयं यः अंशो वर्तते सः सहनय विद्यमान पूर्वपदाच्च इति सूत्रस्यापि विषयो भवितुम् अर्हति। एतस्यां स्थितौ यदि स्वाङ्गाच्चोपसर्जनाद् असंयोगोपधाद् इति सूत्रं प्रबाध्य अस्य सूत्रस्य चारितार्थ्यं दिदृक्ष्यते चेत् तदपि सम्भवति। सहनय विद्यमान पूर्वपदाच्च इति सूत्रेण यद् निषिध्यते तस्य प्रतिप्रसवार्थम् इत्युच्यते चेदपि सूत्रस्य चारितार्थ्यं वक्तुं शक्यते। उभयत्र बद्ध्वापि इदं सूत्रं चरितार्थम् इत्यपि वक्तुं शक्येत। परन्तु प्रथमं बुद्ध्यारूढः यः पदार्थः असंयोगोपधादिति, अनन्तरं नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इति सूत्रमारब्धं, तदा नासिकोदरौष्ठ इत्यनेन सूत्रेण तत्र पठितैः ओष्ठादिभिः शब्दैः असंयोगोपधादिति अंशं बाधित्वा चारितार्थ्यं लभ्यते। ततः परं सहनय विद्यमान पूर्वपदाच्च इत्यस्य बाधनार्थं तस्य पार्श्वे सामर्थ्यं नास्ति इत्यतः सहनय विद्यमान पूर्वपदाच्च इत्यस्य बाधनं नासिकोदरौष्ठ इति सूत्रेण नैव क्रियते।
एतस्यां स्थितौ सहोष्ठा इति रूपं यद्वर्तते तस्यैव साधुत्वम् इति अयम् अंशः लभ्यते। एवं मध्ये पठिताः अपवादाः पूर्वान् विधीनेव बाधन्ते, उत्तरान् विधीन् नैव बाधन्ते। अत्र प्रकृतेऽपि कृद्ग्रहणं यद्वर्तते विध्यर्थकम् इत्युच्यते, तत् कृद्ग्रहणम् अधातु इत्यस्य बाधकं वा उत्तरत्र तद्धितग्रहण प्रतिषेधस्य बाधकम्। तद्धितग्रहणं नियमार्थं वर्तते पूर्वपक्षी मते अपि, अतः तद्धितग्रहणं यद् नियमार्थं तेन तद्धितग्रहणेन च यद् नियम्यते तद्धितान्तस्यैव प्रातिपदिक संज्ञा न तु अन्य प्रत्ययान्तस्य। प्रत्ययान्तस्य चेत् तद्धितान्तस्यैव। तेन कृदन्तस्य प्रातिपदिक संज्ञा नियमेन व्यावृता भवति। तथा सति कृदन्तस्य नियमेन व्यावृता या प्रातिपदिक संज्ञा तस्यां व्यावृतायां प्रातिपदिक संज्ञायां सत्यां कृद्ग्रहणेन पुनर्विधानं क्रियते, अथवा अधातुः इति यः निषेधः प्राप्तः लिड् इत्यादौ तस्मिन् निषेधे पुनर्विधानम् इदं कृद्ग्रहणम् आरभ्यते। इदं प्रथमतः निश्चेतव्यम्। तत्र अधातुरिति यः प्रतिषेधः तस्य प्रतिषेधस्य बाधनमेव युक्तम्। यतोहि मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्। अयं कृदंशः मध्ये पठितः अपवादश्च, अतः तद्धितग्रहण कृत नियमेन व्यावृत्तः यः अंशः तस्मिन् अंशे विधानापेक्षया अधातुरिति प्रतिषिद्धः यः अंशः तस्मिन् अंशे कृद्ग्रहणेन विधानकथनं युक्तं भवति। यतोहि अधातुरिति प्रतिषेधः बुद्ध्यारूढो वर्तते। तं बुद्ध्यारूढम् अधातुरिति प्रतिषेधं लिड् इत्यादिषु स्थलेषु कृद्ग्रहणेन विधानं कृत्वा कृद्ग्रहणं चरितार्थं भवति। एवं चरितार्थे कृद्ग्रहणे तस्य पार्श्वे अन्यस्य कस्यचित् उत्तरांशस्य बाधनाय सामर्थ्यं नास्ति इत्यतः इदं कृद्ग्रहणम् अधातुरित्यस्यैव अपवादकं भविष्यति। एतावता पूर्वपक्षी सिद्धान्तस्तु सुरक्षितः। लिडित्यादौ
विधानार्थं कृद्ग्रहणमिति, परन्तु अपरः दोषस्तावत् समुत्पद्यते तद्धितग्रहणेन तद्धितातिरिक्तप्रत्ययान्तानां प्रातिपदिकसंज्ञा या निषिद्धा वर्तते सः निषेधः अधातुरिति प्रतिषेधविषयः यः कृदन्तः शब्दः तदतिरिक्ते कृदन्त शब्दे अपि प्रवर्तेत। तथा सति कारक इत्यादौ यत्र कृदन्ते शब्दे अधातुरिति प्रतिषेधः नैव प्राप्नोति, कारक इति पदं धातुर्नास्ति, अतः अधातुरिति प्रतिषेधः अत्र नैव प्राप्नोति। यत्र अधातुरिति प्रतिषेधः प्राप्तः तस्मिन् अंशे विधानार्थं कृद्ग्रहणं वर्तते। लिडित्यादौ प्रातिपदिकसंज्ञा सिद्धा, परन्तु कारक इत्यादौ अधातुरिति प्रतिषेधाभावे अधातुरिति प्रतिषेधस्य अप्रवृत्तौ अधातुरिति प्रतिषेधे आरब्धेन कृदंशेन प्रातिपदिकसंज्ञा वक्तुं न शक्यते। तथा सति प्रत्ययान्तस्य चेत् तद्धितान्तस्यैव इति नियमेन कृदन्तस्य यद् व्यावर्तनं क्रियमाणमस्ति तस्मिन् व्यावर्त्ये कारकपदमपि प्रविष्टमित्यतः कारकपदस्य प्रातिपदिकसंज्ञा न स्यात्। इयमापत्तिः कृदंशस्य विध्यर्थकत्वे वक्तव्या। अत्र समाधानद्वयं भवितुमर्हति पूर्वपक्षिपक्षतः दातुम्। एकं समाधानं अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। अत्र इदानीं प्राचीनानां मते कारकशब्दस्य प्रातिपदिकत्वानापत्तिः दोषः आगतः। कारकशब्दस्य इत्युक्ते यत्र कृदन्ते धातुत्वं नास्ति तादृशस्य कृदन्तस्य प्रातिपदिकसंज्ञानापत्तिर्दोषः प्राचीनानां मते आगतः। इदानीं तद्दोषवारणाय प्राचीनैः किञ्चित् यत्यते। तत्र एको न्यायः वर्तते, अनन्तरस्य विधिर्भवति प्रतिषेधो वा। अनन्तरो नाम अव्यवहितः, अव्यवहितस्यैव विधिरपि भवति, अव्यवहितस्यैव प्रतिषेधोऽपि वक्तव्यः। अयमपि न्यायः बुद्धिविषयीभूतः पदार्थः कश्चिद् अव्यवहितो भवति इत्यतः अत्यन्तसामीप्यात् यः अर्थः बुद्धिविषयीभूतः तस्यैव विधिर्वा प्रतिषेधो वा वक्तव्यः। अत्र किम अनन्तरं किंच सान्तरं
व्यवहितम् इति चेत् स्पष्टं वर्तते। अर्थवदधातुरप्रत्ययः इति सूत्रं। तत्र अधातुः इति यद्वर्तते ततः परम् अप्रत्ययः इति एकं पदम् इतोपि वर्तते। पुनः विधेयांशः प्रातिपदिकम् इत्यपि। ततः परं कृद् इत्ययम् अंशः उपलभ्यते। तस्य अव्यवहितोत्तरमेव तद्धितपदमस्ति। कृत् तद्धित समासाश्च। अत्र सूत्रेषु एव विद्यमानानां पदानां परस्परं सान्तरत्वं दृश्यमानमस्ति। अर्थवदधातुरप्रत्ययः इति सूत्रे अधातुपदं यद्वर्तते तद् अनन्तरं नास्ति, सान्तरं वर्तते। अनन्तरस्यैव विधिर्वा प्रतिषेधो वा वक्तव्यः भवति। अनन्तरं तु किमस्ति? तद्धितग्रहणमस्ति। कृद्ग्रहणस्य अनन्तरम्, अनन्तरम् इत्युक्ते पश्चात् इति नहि, अनन्तरम् इत्युक्ते अव्यवहितं। कृद्ग्रहणस्य अव्यवहितं किमस्ति? तद्धितग्रहणमस्ति। अतः तद्धितग्रहणं यद्वर्तते तेन नियमार्थकतद्धितग्रहणेन यद् व्यावर्त्यते तस्मिन् अंशे विधानार्थं कृद्ग्रहणम् इति उच्येत। तदानीं कारकशब्दे दोषो न भवति। यतोहि प्रत्ययान्तस्य चेत् तद्धितान्तस्यैव प्रातिपदिकसंज्ञा, न तु तद्धितातिरिक्तप्रत्ययान्तस्य इति नियमेन यत् कृदन्तस्य प्रातिपदिकसंज्ञायाः व्यावर्तनं कृतं अव्यवहितं, तदेव अव्यवहितं निषिद्धं अंशमादाय तस्मिन्नेव निषिद्धांशे कृद्ग्रहणं विध्यर्थकम् इत्युच्यते चेत् तद्धितातिरिक्त कृत प्रत्ययान्तानां प्रातिपदिक संज्ञा कृत अंशेन विधातुं शक्यते। अयञ्च कृत प्रत्ययः नोल् प्रत्ययः तद्धितातिरिक्तः कृद् वर्तते। अतः तदन्तत्वात् कारक शब्दस्य प्रातिपदिक संज्ञा सिद्ध्यति इति यदि उच्येत तदा पूर्वपक्षिणः प्रतिज्ञाहानिरेव स्यात्। पूर्वपक्षिणा किं प्रतिज्ञातमासीत्? अधातुरिति प्रतिषेधे कृद्ग्रहणं विध्यर्थकम् इति प्रतिज्ञातमासीत्। इदानीं किमुच्यमानमस्ति? कारक इत्यादौ दोषः समागतः इति कृत्वा तत्र दोषवारणाय तद्धितग्रहणेन तद्धितातिरिक्तप्रत्ययान्तानां प्रातिपदिकसंज्ञायाः प्रतिषेधे प्राप्ते कृद्ग्रहणं विध्यर्थकम् इति इदानीं वक्तव्यम्। तथा सति अधातुरिति प्रतिषेधे कृद्ग्रहणं विध्यर्थकम् इति प्रतिज्ञा विहन्यते। अतः प्रतिज्ञाहानि स्यात्। लिडित्यादौ कागति इति तु अन्या कथा। एतावता
एवं वक्तुं नैव शक्यते। अस्तु तर्हि अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायः न प्रवर्तताम्। अयं कृदंशः अपवादो वर्तते। अतः उत्सर्गसमानदेशाः अपवादा भवन्ति। तस्मात् उत्सर्गः यः निषेधो वर्तते, निषेधो नाम तद्धितग्रहणेन यः नियमः अंगीकृतः तेन नियमेन यद् व्यावर्त्यते तद् व्यावर्त्यम्। तस्मिन् व्यावर्त्ये अवश्य प्राप्तौ कृद्ग्रहणमिदम् आरभ्यते। इत्युक्ते सर्वस्मिन्नपि कृदंशे तद्धितातिरिक्त प्रत्ययान्तानां प्रातिपदिकसंज्ञा निषेधः प्राप्नोति। तथापि कृदंशः आरभ्यते इत्यर्थः। अतः यत्कर्तृक अवश्य प्राप्तौ इत्युक्ते तद्धित ग्रहणकृत नियमस्य अवश्य प्राप्तौ अयं कृद्विधिः आरभ्यते। अतः अयं कृद्विधिः तस्य इत्युक्ते तद्धित ग्रहणकृत नियमस्य अपवादो भविष्यति। तथा सति कारक इत्यादौ कृद्ग्रहणेन अपवादत्वात् प्रातिपदिक संज्ञा सिद्ध्यति इति उच्येत। तदपि वक्तुं न शक्यते। यतोहि एवमपि उच्यमाने प्रतिज्ञाहानिः सुस्थिरा एव। प्रतिज्ञा आसीत् अधातुरिति प्रतिषेधे प्राप्ते लिडित्यादौ प्रातिपदिक संज्ञा सिद्ध्यर्थं कृद्ग्रहणमिति। इदानीं किमुच्यमानमस्ति? अधातुरिति प्रतिषेधे प्राप्ते कृद्ग्रहणमिति नहीं, अपितु तद्धित ग्रहणकृत नियमेन कृदन्तानां व्यावर्त्ये प्राप्ते तत्र विधानार्थं कृद्ग्रहणमिति उच्यमानमस्ति। अतः प्रतिज्ञाहानिः इदानीमपि वर्तते। अतः एवमपि वक्तुं न शक्यते। इतोपि एकं समाधानं यदि उच्येत पूर्वपक्षिभिः, अत्र तावत् लिडंशे अन्या स्थितिः। कारक इत्यत्र लिडंशे च उभयत्रापि अधातुरिति प्रतिषेधोपि प्राप्नोति कृदंशे, तद्धित ग्रहणकृत नियमेन प्रतिषेधोपि प्राप्नोति। एवं कृदंशे प्रतिषेधद्वयं वर्तते। तत्र लीड् इत्यत्र अधातुरिति प्रतिषेधः यः प्राप्नोति पुनश्च कारक इत्यत्र अधातुरिति प्रतिषेधः नैव प्राप्नोति।
तत्र तावत् कृदंशः यः वर्तते सः कृदंशः सकलं कृतमादाय कृदन्तत्वावच्छेदेन संपूर्णस्य कृदन्तस्य प्रातिपदिकसंज्ञां विधत्ते। इदानीं प्रातिपदिकसंज्ञा संपूर्णस्य या विधीयमाना अस्ति तत्र तावत् इदं द्रष्टव्यं कारक इत्यत्र प्रातिपदिक संज्ञायां कर्तव्यायां अधातुरीति प्रतिषेधे प्राप्ते कृद्ग्रहणं विधायकं स्वीकर्तव्यम् अथवा तद्धितग्रहण प्रतिषेधे प्राप्ते कृद्ग्रहणं विधायकम् अंगीकर्तव्यम् इति जिज्ञासायां विप्रतिषेधे परं कार्यम् विप्रतिषेधे परं कार्यम् इति नियमेन परत्वात् बलवत्तायां सिद्धायां कृदंशेन तत्र तावत् विधानं क्रियते लिड् इत्यादौ। एवं सति येन नाप्राप्ति न्यायेन अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायेन च कारक इत्यस्य सिद्धिः विप्रतिषेधे परं कार्यम् इति परकार्यत्वाच्च लिड् इत्यादौ अधातुरिति प्रतिषेधापेक्षया कृदंशस्य परत्वात् कृदंशेन प्रातिपदिक संज्ञायां कृतायां न प्रतिज्ञाहानिः इति यदुच्यते तदपि न समीचीनम्। यतोहि भवद्भिः अधातुरिति प्रतिषेधापेक्षया कृद इति विध्यंशस्य परत्वात् बाधः इति वक्तव्यम्। तत्र विप्रतिषेधः अवश्यं वक्तुं शक्यते। अधातुरिति अंशस्य अन्यत्र चारितार्थ्यं वर्तते यत्र धातुमात्रं वर्तते प्रत्ययश्च नैव उत्पन्नः भूसत्तायाम् इत्यादौ। कृदंशस्य चारितार्थ्यं यत्र अधातुरिति नैव प्राप्नोति कारक इत्यादौ तादृशे स्थले येन नाप्राप्ति न्यायेन कृदंशस्य चारितार्थ्यम्। एवं उभयोः तत्र तत्र चारितार्थ्ये एकत्र युगपत् लिड् इत्यत्र प्राप्नोति अधातुरिति प्रतिषेधोऽपि प्राप्नोति धातुत्वस्य विद्यमानत्वात् कुय्विद् विजन्ताः धातुत्वं न जहति इति न्यायेन अथ च कृदन्तत्वादपि कृदंशेन प्रातिपदिक संज्ञा विधानं च प्राप्नोति। एवं लिडित्यत्र उभयोः युगपत् प्राप्तौ
कतरं कार्यं कर्तव्यम् इति जिज्ञासायां विप्रतिषेधे परं कार्यम् इति न्यायेन कृदंशस्य परत्वात् लिडित्यत्र प्रातिपदिकसंज्ञा सिद्धा एवं कारक इत्यत्रापि प्रातिपदिकसंज्ञा सिद्धा अथ च न क्वचिदपि दोषः इति यदि प्राचीनैः उच्येत तदा तदपि न समीचीनम्। यतोहि निषेधाश्च बलीयांसः इति हि न्यायो वर्तते। निषेधानां सर्वापेक्षया बलवत्वम् अंगीकृतं। तत्र स्वकीय उपजीव्यापेक्षयापि निषेधानां बलवत्वम्, अंतरंगापेक्षयापि निषेधानां बलवत्वम्, एवं स्वकीय उपजीव्यं बद्धुं सामर्थ्यवान् यः निषेधः सः परं न कथं बध्नीयात्। अतः परं बद्धुं परं न कथं बध्नीयात् इत्यतः कारणात् निषेधानां सर्वतो बलवत्वं यदुक्तमस्ति तत्र भवद्भिः निषेधोऽपि परत्वाद् बाध्यते इति यत् उच्यते, अयम् अधातुरिति निषेधः परत्वात् कृद इत्यंशेन बाध्यते इत्युच्यते, तदा निषेधाश्च बलीयांसः इति यः अयं न्यायः तस्य विरोधः कृतः स्यात्। निषेधानां पार्श्वे तावत् सामर्थ्यं भवति यत् निषेध्यस्य ज्ञानमन्तरा निषेधाः नैव प्रवर्तन्ते इत्यतः निषेध्य ज्ञानाय विधिशास्त्रं यद् अपेक्षितमस्ति तदेव विधिशास्त्रमपि इमे निषेधाः बध्नन्ति। तावत् सामर्थ्यं निषेधानां यद् वर्तते तादृशाः निषेधाः यदि केनचित् शास्त्रेण परत्वाद् बाध्येरन् विधिशास्त्रेण तद् नैव उचितं वर्तते इत्यतः निषेधाश्च बलीयांसः इति न्यायसत्वात् तन्याय विरोधो मा भूद् इत्येतदर्थं भवद्भिः कृदंशस्य परत्वात् बाधकत्वकथनं नैव शक्यते वक्तुम् इत्यतः परत्वाद् बाधः इत्यपि न समीचीनम्। तथा सति प्रतिज्ञाहानिर्वा कारक इत्यत्र दोषो वा इति उभयतः स्पाशारज्जु वर्तते। प्राचीनानां मते ततः उपरिष्टात् इतोपि पूर्वपक्षी प्रत्यवतिष्ठेत। इदं सर्वं बाध्यविशेषचिन्तायां विचार्यते। अत्र तावत् यदि बाध्यसामान्यचिन्ता क्रियेत तदानीं दोषः न स्यादिति समाधातुम् उद्युङ्क्ते। बाध्यसामान्यचिन्ता नाम येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति या परिभाषा वर्तते तस्यां परिभाषायां येन इति यत्पदेन
कः ग्रहीतव्यः इति जिज्ञासा वर्तते। तत्र यत्पदेन स्वातिरिक्तः कश्चिदपि गृह्येत इति उच्यते चेत् स्वातिरिक्तशास्त्रेण येन केनचित् शास्त्रेण यत् अवश्यं प्राप्यते स्वातिरिक्त शास्त्रकर्तृक अवश्य प्राप्तौ इदं शास्त्रम् आरभ्यते। अतः स्वातिरिक्त सर्वशास्त्रबाधकत्वम् अस्य इत्ययम् अर्थः लभ्यते। अयमेव अर्थः बाध्यसामान्यचिन्तायाम् उच्यते। भाष्यकारेण च यदि उदाहरणं लभ्येत तदानीम् एतादृशोऽपि अर्थः वक्तुं शक्यते इति अङ्गीकृतम्। अत्रापि बाध्यसामान्यचिन्तायां यदि कृदंशः यः वर्तते सः अपवादांशः अस्ति, अतः कृदंशे कृद इत्येतत् शास्त्रम् अतिरिच्य तस्माद् भिन्नेन येन केनचित् शास्त्रेण यत्किमपि प्राप्नोति तत्सर्वं बाध्यते कृदंशेन इति उच्यते चेत् तद्धितग्रहणकृत नियमेन कारकशब्दस्य या व्यावृत्तिः तस्मिन्नपि अंशे अनेन कृद्ग्रहणेन विधानम् अधातुरिति प्रतिषेधे प्राप्ते तस्मिन्नपि अंशे कृद्ग्रहणेन विधानम् इति वक्तुं शक्यते। बाध्यविशेषचिन्ता तु एवं समानविषयतायां सत्यामपि येन नाप्राप्ते इत्येतस्मिन् न्याये यत्पदेन यत्कर्तृक अवश्य प्राप्तौ इति यदुच्यते तत्र यः कश्चित् कार्यविशेषः यदि गृह्येत यत्किंचित् शास्त्रविशेषः यदि गृह्येत तदा यावता अस्य शास्त्रस्य चारितार्थ्यं सः अंशः कः इति जिज्ञासायां तावन्तम् अंशमात्रमादाय यदि बाध्यबाधक भावचिन्ता प्रवर्तते तदानीं बाध्यविशेषचिन्ता भवति। एवं बाध्यविशेषचिन्ता अपि भाष्यानुमोदिता एव वर्तते इत्यतः बाध्यविशेषचिन्ता भवतु, परन्तु बाध्यसामान्यचिन्तायाम् इदं कृद्ग्रहणं तद्धितग्रहणकृत नियमेन व्यावर्त्यं पुनर्विधत्ते, अथ च अधातुरिति प्रतिषेधे अपि विधानं क्रियते इत्युच्यते चेत् कारक इत्यत्र प्रातिपदिकत्वानापत्तिरपि नास्ति, स्वकीय प्रतिज्ञा हानिरपि नास्ति। एवं सति प्राचीनानां मते न कश्चित् दोषः इत्युच्यते। तदानीं यदि बाध्यसामान्यचिन्तायां कृद्ग्रहणं विध्यर्थम् इत्युच्यते तदानीं तत्सत्यं भवतु नाम कारकशब्दस्य प्रातिपदिकसंज्ञा सिद्धा, प्रतिज्ञा हानिश्च नैव जाता। तथापि मद्विषये यद्यत् प्राप्यते तत्सर्वं मया
बाध्यते इति उच्यते चेत् कृद् विषये समासग्रहणकृत नियमेनापि किंचित् निषिध्यते। यथा तद्धितग्रहणकृत नियमेन कारक इत्यस्य व्यावृत्तिः कृता, तद्वदेव समासग्रहणकृत नियमेन मूलकेनोपदंशं भुङ्क्ते इत्यत्र मूलकेनोपदंशम् इति यद् अयं समुदायो वर्तते, अयं समुदायः समासग्रहणकृत नियमेन व्यावृत्तः समुदायो वर्तते। अस्य समुदायस्य प्रातिपदिक संज्ञा नैव कर्तव्या अस्ति। समासग्रहणकृत यः नियमः तेन नियमेन मूलकेनोपदंशम् इत्यस्य प्रातिपदिक संज्ञा निषिध्यते। अत्र प्रातिपदिक संज्ञा नैव प्राप्नोति, अतः मूलकेन इति तृतीया श्रूयमाना अस्ति। प्रातिपदिक संज्ञायां तृतीया लुप्येत। एवं समासग्रहणकृत नियमेन व्यावृत्तोऽयम् अंशः मूलकेनोपदंशम् इति कृदन्तः अंशः। यथा कारक इति कृदन्तः अंशः तद्धितग्रहणकृत नियमेन व्यावृत्तः कृदंशेन विधीयते, अतः कारक इत्यस्य प्रातिपदिक संज्ञा ततः स्वाद्युत्पत्तिश्च सिद्ध्यति। तद्वदेव मद्विषये यद्यत् प्राप्तं तत्सर्वं मया बाध्यते इत्युच्यते चेत् कृद् विषये समासग्रहणकृत नियमेन यद् मूलकेनोपदंशम् इत्यस्य व्यावर्तनं प्राप्तं तत्र कृद् ग्रहणेन पुनर्विधानं स्यात्, कारक इत्यादौ यथा। तथा सति समासेन मूलकेनोपदंशम् इत्यस्य व्यावृत्तौ कृतायां सत्यामपि भवदुक्तरीत्या कृदंशेन पुनर्विधानं कृतं स्यात्। तथा सति मूलकेनोपदंशम् इत्यस्य कृदन्तत्वात् प्रातिपदिक संज्ञायां तृतीयायाः लोपापत्तिः स्यात्। एवं इयम् अतिव्याप्तिः बाध्यसामान्यचिन्तायाम्, अतः बाध्यसामान्यचिन्तायां कृद्ग्रहणं विध्यर्थकम् इति वक्तुं न शक्यते। बाध्यविशेषचिन्तायामेव वक्तव्यम्। बाध्यविशेषचिन्तायां कारक इत्यादौ दोषवारणाय उत्तरत्र तद्धितग्रहणे निषेधे प्राप्ते कृद्ग्रहणं विध्यर्थकम् इत्युच्यते चेत् प्रतिज्ञाहानिः। प्रतिज्ञारक्षणाय यदि अधातुरिति प्रतिषेधः यः प्राप्नोति तस्यैव विधानार्थं कृद्ग्रहणम् इत्युच्यते चेत् कारकशब्दे प्रातिपदिकत्वानापत्तिर्दोषः। इमे दोषा अत्र भवन्ति। अत्र सिद्धान्तिमते तु मूलकेनोपदंशम् इत्यत्र दोषो नास्ति। यतोहि अत्र कृन्नियमः कृद्ग्रहणमपि नियमार्थं भवति, तद्धितग्रहणमपि नियमार्थं भवति, समासग्रहणमपि नियमार्थं भवति सिद्धान्ते। एवं तृतीयस्यापि नियमार्थत्वे मूलकेनोपदंशम् इत्यत्र नियमद्वयं प्राप्नोति। कृन्नियमः अत्र प्रवर्तेत, समासनियमो वा प्रवर्तेत इति जिज्ञासायाम् उभयोः नियमयोः युगपत् प्राप्तौ परत्वाद् व्यवस्थायां
समासग्रहणकृत नियम एव अत्र बलवान् भवति। अतः समासग्रहणकृत नियमेन मूलकेनोपदंशमित्यस्य व्यावृत्तिर्भविष्यति। तथा सति मूलकेनोपदंशमित्यस्य प्रातिपदिकसंज्ञा न भविष्यति। एवं सति सिद्धान्तपक्षे नैव दोषाः, पूर्वपक्षे तु इमे सर्वेपि दोषाः विद्यन्ते। इत्यतः एतेषु दोषेषु सत्सु कृद्ग्रहणस्य विध्यर्थकत्वं नैव वक्तव्यं, नियमार्थकत्वमेव अङ्गीकर्तव्यम्। एवं कृद्ग्रहणस्य विध्यर्थकत्वासम्भवे भट्टोजीदीक्षितस्य मनोरमाग्रन्थः यः तद्धितग्रहणमात्रपरको दृश्यते श्रूयते, तस्य ग्रन्थस्य कृद्ग्रहणोपलक्षकत्वाङ्गीकारेण कृत्तद्धितग्रहणयोः उभयोरपि नियमार्थकत्वाङ्गीकारेण उभयोरपि प्रत्यान्तपर्युदासे प्रमाणत्वेन ग्रहणं ग्रन्थकारेण चिकीर्षितम् इति वक्तव्यं। तथा सति श्रूयमाण भाष्यसंगतिरपि आञ्जस्येन संभवति। इमं सर्वं विचारजातं मनसि कृत्यैव शब्दरत्नकारेण तद्धितग्रहणस्य उपोदबलकत्वं वदतः भट्टोजीदीक्षितस्य ग्रन्थे कृदंशे प्रश्नम् अनुद्भाव्य तद्धितांशे एव प्रश्नः उद्भाव्यते शब्दरत्नकारेण न च इत्यादि। यदि शब्दरत्नकारस्य कृदंशे नियामकत्वम् अनभिप्रेतं स्यात् तदा कृदंशे प्रश्नमुद्भाव्य तस्य समाधानं शब्दरत्नकारेण वक्तव्यमासीत्। एवं शब्दरत्नकारेण नैव उच्यमानमस्ति इत्यतः शब्दरत्नकारस्य मनसि कृदंशोऽपि तद्धितवत् उपोद्बलकः भवितुम् अर्हति इति वर्तते इति ज्ञायते। अतः न च इत्यादि न च अस्यापत्तिम् इहि इत्यादौ इत्यादि यः शब्दरत्न ग्रन्थः अस्ति सः अत्र आरभ्यते। तत्र तद्धितग्रहणस्य नियमार्थकत्वं मूलकृता उक्तम्। अस्यापत्तिम् इहि इति ई शब्दे अ-ङस् इ इत्यस्याम् अवस्थायाम् अस्यापत्तिम् इ इत्यत्र केवलं प्रकृतिमात्रस्य लोपे इ इति प्रत्ययमात्रम् अवशिष्यते। तस्य तद्धितप्रत्ययस्य पूर्वसूत्रे प्रत्ययान्तपर्युदासाभावे प्रत्ययमात्रपर्युदासे गृह्यमाणे प्रत्ययत्वेन इ इत्यस्य प्रातिपदिकसंज्ञा न स्यात्। तत्र प्रातिपदिकसंज्ञा विधानार्थम् इदं तद्धितग्रहणम् आवश्यकं वर्तते। तेन तद्धितग्रहणेन पूर्वस्मिन् सूत्रे प्रत्ययान्तपर्युदासः ज्ञापयितुं नैव शक्यते इति पूर्वपक्षीकृत्य इ इत्ययं प्रत्ययमात्रं वर्तते। तथापि अ-ङस् इ इत्यस्याम् अवस्थायां या प्रातिपदिकसंज्ञा सा प्रातिपदिकसंज्ञा इ इत्यत्रापि लब्धुं शक्यते। अतः तत्र विधानार्थं तद्धितग्रहणस्य विध्यर्थकत्वं नैव वक्तुं शक्यते। एतावता पूर्वस्मिन् सूत्रे प्रत्ययान्तपर्युदासः यदि न स्यात् तर्हि उत्तरसूत्रे तद्धितग्रहणं व्यर्थं स्यात्, कृद्ग्रहणमपि व्यर्थं स्यात्। अतः उत्तरसूत्रे तद्धितग्रहणात्
कृत ग्रहणाच्च अर्थवद धातुर प्रत्यय प्रातिपदिकम इत्येतस्मिन् सूत्रे प्रत्यांत पर्युदासोपि वर्तते इति अवगम्यते। तस्मात् उत्तरत्र सूत्रे कृत तद्धितयोः ग्रहणात् पूर्वसूत्रे प्रत्यांत पर्युदासः अवश्यं वक्तव्यः। स च पर्युदासः सकृत् प्रत्ययपदेन नैव लब्धुं शक्यते। अतः सूत्रे एकशेषादिना आवृत्त्या तंत्रेण वा प्रत्ययपदं प्रत्यांतपरतया अपि व्याख्यातव्यम् इत्ययम् अंशः मनोरमाकारेण उक्तः। एतावत् सर्वं मनसि कृत्यैव भट्टोजीदीक्षितेन सिद्धान्तकौमुद्याम् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इत्यस्य सूत्रस्य वृत्तौ धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इत्येतावान् अर्थः उक्तः। तत्र प्रत्ययान्तं च वर्जयित्वा अयमपि अंशः निवेशितः। अद्य एतावदेव। अग्रिमे कालांशे पुनः अग्रिमं ग्रन्थं विचारयिष्यामः। नमो नमः।